ओम हरि ओम स्वस्ति स्वस्ति न इंद्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदश्वा मरुतः पृष्णिमातरः शुभं यावानो विदधे जगमयः अग्निर्जीव्यामनवः सूरच्छतो वीर्यसेमहि देवहितं यदायुः शतमिन्नुशरदो अन्तिदेवायद्रानशकराजरशं तनो नाम पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरिखता योर्गन्त्योः अदितिद्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनितमम् द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि यतो यतः शमीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु सर्वारिष्ट शान्तिर्भवतु अक्षतम् अक्षतेषु पुष्पं पुष्पेषु सम्लित्वा